चण्डी शापविमोचनम्। ॐ अस्य श्रीचण्डिकाय ब्रह्मश्रीविश्वामित्रशापविमोचनमन्त्रस्य वसिष्ठनारदसंवाद सामवेदाधिपति ब्रह्माणऋष्य सर्वैश्वर्यकारणसेतुं दुर्गा देवता चरित्रत्रय बीजं बीजं ब्रह्मशक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमोक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे विनियोगः। ॐ ह्रीं प्रेतस्वरूपिणे मधुकीटं मर्दिने ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ शम्बुद्धिस्वरूपिणे महिषासुरसेननाशिने ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ रं रक्तस्वरूपिणे महिषासुरमर्दिने ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ क्षुं क्षुधास्वरूपिणे देवमिता ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ छां छायास्वरूपिणे दूतसंवादिने ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ शं शक्तिस्वरूपिणे धूम्रलोचनघातिने ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ चण्डमुण्डमर्दकारिणे ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ क्षां शान्तिस्वरूपिणे रक्तबीजवधकारिणे ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ जां जातिस्वरूपिणे निष्मवधकारिणे ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ लं लज्जास्वरूपिणे सुमतकर्णे ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ शां शान्तिस्वरूपिणे देवस्तुत्यै ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ शं शब्दस्वरूपिणे सकलफलदात्रे ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ गां गान्धिस्वरूपिणे राजवरप्रदायै ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ मां मातृस्वरूपिणे विक्रमसहित ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ ह्रीं श्रीं दुं दुर्गायै संसत्सर्वेश्वरकार्य शापविमुक्तव। ॐ ऐं ह्रीं क्लीं नमः शिवाय वैदिकवचस्वरूपिणे ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ क्लीं काल्ये काले नमः स्वाहाय ब्रह्मश्रीविश्वामित्रशापविमुक्तव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी सरस्वती स्वरूपिणे त्रिगुणात्मिकायै दुर्गादेव्यै नमः। इत्येवमिमां मन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्यादेव न संशयं न जानाति चण्डीपाठं करोति आत्मानं चैव दातारं क्षीरं कुर्यां न संशय। श्रीदुर्गार्पणमस्तु। ॐ श्रीचण्डीकवचस्य ब्रह्मर्षिणश्चन्दा चामुण्डा देवता कन्यासौतमातृबीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीतेर्तेर्सतीपाठं विनियोगः। ॐ नमः चण्डिकाय मार्कण्डेवाच। ॐ यद्गुह्यं परमं लोके संरक्षाकरणं यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति वै विप्र सर्वतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व मामुनि। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकृतानि उक्तानि तानि नामानि ब्रह्मणैव महात्मना अग्रनाथ हिमानस्तु शत्रुमतिर्गुणे विषमे दुर्गमे चैव याता शरणं गताः न तेषां जायते किञ्चित् समावरणसङ्कटे नापदं तस्य पश्यामि शोकदभयं नहि येस्तु भक्त्यस्मदा नूनं तेषां दिव्यायते। ये तां स्मरन्ति देवेषु यक्षसेतां न शुच्यते सन्तातु चामुण्डा वाराही महिषासना ऐन्द्रिकसमारूढा वैष्णवी गरुडासना माहेश्वरी शारूढा कौमारी शिवाना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवीश्वरी वृषवाहना ब्राह्मणसमारूढा सर्ववर्णभूषिता इत्येतामातर सर्वा सर्वयोगसमन्विताः नानावर्णशोभाढा नानारत्नभूषिताः दृश्यन्ते रथमारूढा दिव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिमलं च मुसलायुधं केचकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शाङ्गमायुधमत्मं दैत्यानां देहनाशाय भक्तानामव्याय च धार्यन्तादानिदं देवानां च दैवे नमस्ते महारुद्रे महाघोरे पराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यमर्चितमामन्त्रयाग्नेयामग्निदेवता दक्षिणे वधवाराहि नैऋतां खड्गधारिणी प्रतीचां प्रातिचां रक्षेद्वायव्यामृगवाहिनी उदिचां पादकौमारी शल्यां शूलधारिणी ब्रह्माणि मे रक्षेत् वैष्णवी तदा एवं तदिशवृक्षे चामुण्डा शिववाहना जयामि चाकदा पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता चिकामुद्योतिनी रक्षेतु मां मूर्धनि व्यवस्थिता। बालाधरिलाक्षे च भ्रवणक्षे तेजस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमगण्डा च नासिके शङ्किनी चक्षुषोर्मध्ये सुग्रीवद्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले सुगन्धा च उत्तरोष्ठे चर्चिकाधरे चामृतकला जीवायं च सरस्वती गन्धामृतकौमारी खण्डदेशे तु चण्डिका घण्टिका तत्र घण्टा च महामायदालुके कामाक्षेभ्यं रक्षेत् वाचं मे सर्वमङ्गलम्। ग्रीवायां भद्रकाली च पृष्ठवंशे धनोदरीय ग्रीवायां गण्डे नलिकां नलकूपरिस्कन्धे घटिनी रक्षेत् बाहुं मे वज्रधारणे देवदण्डी रक्षेदम्बे काजाङ्गुलिशुशानकाञ्चूलेश्वरी रक्षेत् भूषो स्तवक्षे महादेवी मनसोऽग्निनाशने देवी त्रिशूलधारिणी नाभौ स कामिनी रक्षेत् गुह्यं गुहेश्वरदानभूतना कामिकां वैषं पदे महेशवाहिनी कक्षां भगवती रक्षेत् जानुनि विन्ध्यवासिनी शङ्खे महाबला रक्षेत् सर्वकामप्रदायिनी कल्पयो नासिंही च पादपृष्ठे पादाङ्गुलिषु रक्षेत् पदे पादतलवासिनी नकान्तसागराली जगैशाचैवोर्ध्वकेशनिरोमगोपेषु तदा रक्तमञ्जावसामां च न्यस्ति मेधांसि पार्वती आन्ध्राणिकालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कविचूडामणिज्वाला मुखेन गज्जालभेदा सर्वशक्तिषु नक्षत्रं ब्रह्माण्डं विरक्षे छायां चैतैश्वरदाहङ्कारमनोबुद्धिं रक्षे मे धर्मदाने प्राणापानदाव्यानमुदानं च समानकं वज्रहस्ता च रक्षेत् प्राणं कल्याणशोभनारसे रूपे च गन्धे च शब्दस्पर्शे च योगिनी सत्त्वमजस्तमश्चैव रक्षे नारायणी सदा योगिवाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मं च विद्यानं विद्यां च करुणेन गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रान् रक्षे महालक्ष्मी भार्यां रक्षतु भैरवी बन्धानं सदा रक्षे मार्गं श्रीमद्गति तदा राजमाये महालक्ष्मी विजया सर्वत्र स्थिता रक्षायं दुत्स्थानमर्जितं गवजेन तु संरक्ष मे देवी जयन्ती भावनासि पदमेकं न गच्छेत् इति च योमात्मनकवचेन वृतं नित्यं यत्र यत्र विजति तत्र तत्र लाभस्य विजयः सर्वकामिका यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमन्त्रं प्राप्स्यते योगिनी निर्भयो जायते मर्तः इदं तु देव्या कवचं देवानां यपठेत् दुष्यन्तं प्रध्यानदा देवी कलाभयतसस्त्रैलोक्यशुभराजितशिवेशतं सागरं देवसिता नश्यन्ति व्याधि सर्वे लुप्ता विस्फोटकादि सर्वं चैव तत्रं च वियदुषम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखे चराश्चैव जलजाचोपदेशिका स जगुल्या माला ढाकिनी शाकिनी दर्शना दूरा ढाकिनी च मामला गणपति च राक्षसाः ब्रह्मणज वेदाना कूष्माण्ड भैरवादन शंकराच च भगवजयति संसदे भानुनदे भवे तेज रागे तेज धिकर्मं श्रवणे सोऽपि गीतिमूर्तिमतले जपेत् संसदे चण्डीं कृत्वा तद्वचं यावत् भोङ्गलं दन्ते शिशिर्घनकारणं तावत् मे दिनं सति भद्रभद्रे हन्ते मनस्नानं पुरुषोनितं महामहाप्रसाद लभते परमं रूपं शिवेन समुद्रं स्वस्ति ओं श्री दुर्गार्पणमस्तु। अस्य श्रीकलास्तोत्रमन्त्रस्य विष्णुऋषिचन्द्र श्रीमात्मदेवता श्रीब्रह्मा प्रीतये सप्तति पाठाङ्गदेवी नियोगः नमः चण्डिकायै। मार्कण्डेयोवाच ॐ जयन्ति मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूताद्यहरिणि जय सर्वगते देवी कालरात्रि नमस्ते मधुकैटविद्राविदात्रि वरदे नमः। रूपं देहि जयन्ते शो देहि दिशो जय महिषासुरनाशे भक्तानां सुखदे नमः। रूपं देहि जयन्ते शो देहि दिशो जय रक्तबीजपदे देवी चण्डमुण्डविनाशिनि रूपं देहि जयन्ते शो देहि दिशो जय शुम्भसुम्भसुधूम्रसमर्दने रूपं देहि जयन्ते शो देहि दिशो जय वृन्दावने देवी सर्वसौभाग्यदायिनि रूपं देहि जयन्ते शो देहि दिशो जय अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि रूपं देहि जयन्ते शो देहि दिशो जय न तेभ्यः सर्वदा भक्त्या वञ्चन्ति कृताभये रूपं देहि जयन्ते शो देहि दिशो जय स्तुभति भगवति गुरुं तां चण्डिके वेदनाशिनि रूपं देहि जयन्ते शो देहि दिशो जय चण्डिके सुतं ये तामसि भक्त्या रूपं देहि जयन्ते शो देहि दिशो जय देवी सौभाग्यमारोग्यं देहि मनसुखं रूपं देहि जयन्ते शो देहि दिशो जय देवी दुष्टां नाशं देहि विमोचकै रूपं देहि जयन्ते शो देहि दिशो जय। विदेहि देवी कल्याणं विदेहि परमां शुभं रूपं देवी जयन्ति दिशो जय दिशो जय सुरासुरयोद्धन कृष्ण चरणेभ्यो रूपं दे जयन्ति दिशो जय दिशो जय विद्यावन्तं यशवन्तं जय लक्ष्मीवन्तं जनं रूपं दे जयन्ति दिशो जय दिशो जय प्रसन्न दर्पण जनुके वरदाय मे रूपं दे जयन्ति दिशो जय दिशो जय चतुर्भुज चतुर्भुज परमेश्वरी रूपं दे जयन्ति दिशो जय दिशो जय कृष्ण हे देवी शरणप्रदस्तामिके रूपं दे जयन्ति दिशो जय दिशो जय हिमाचल सुधानाथ सुस्ते परमेश्वरी रूपं दे जयन्ति दिशो जय दिशो जय इंद्राणिपति सदवा पूजिते परमेश्वरी रूपं दे जयन्ति दिशो जय दिशो जय देवचंद्र दुर्दंड सर्वनाशने रूपं दे जयन्ति दिशो जय दिशो जय देव वदनसुरन्तामदन्तानुभूतिर्भिके रूपं दे जयन्ति दिशो जय दिशो जय मध्यमधर्मं दे मृदानुसरणे तारणं संसार सागर सकल भावनां पठित्वा दुमस्तु पठेन सप्तसदे संघ सर्वमाप्नोति समदाम्। ओम श्री दुर्गार्पणमस्तु। ओम श्री किलमंत्र सहस्रसंधा श्री मासुदेवता श्री मा प्रीतिर्थ सदसति मारंगते विनियोगमश्चन्द्रिकायै मार्कण्डेय वाच। ओम शुद्ध ज्ञान देहाय त्रिवेदि दिवशेषे नमः वरदारणे सर्वेदं विजानीयान् मन्त्रणमविकीर्यं स्वविषमाप्नोति सद्व्यभितत्परं सिद्धन्तोच्चाटनादिनि वस्तुनि सकलानवेदिनि स्वदां देवी विनाचापि सिद्ध्येत सर्वं चाटनादिकं गणं सिद्ध्यन्ते लोकं कर्मवर चत्वारि मन्त्रयामास सर्वं विवेदं सुरक्षितं चण्डिकायत जगज्जगारस समाप्तेन च पुण्यस्य यदा यदा वन्देन्द्रं स्वविषमाप्नोति सर्वमेव शंसे कृष्णामराजपदसां स्वस्ति सुक्तस्य कौशिकः विश्वादिश्रियोदित पूर्वब्राह्मणनिवदो देवता ज्योतिषा पद्येतमः समामसीतोषन्तिव्यादेवेद्वस्तेतमः सानो देयस्याभ्यां नीतिवनवक्षमे नमस्तिं वयः निग्रामं सविचत निपतन्तो निवजनं निषेधाशिदर्धना याव्यावृकं वृकं यवसेन मूर्मे हरसुदरा भाविषतमा कृष्ण विक्रमासिता विषयने वयात उपदेकाय वा गणेश राधेस्तों जीविषस्य दुर्गार्पणमस्तु। ॐ विश्वेश्वरीं जगद्धात्रीं सिंहारकारिणीं निद्रां भगवतीं विष्णुतुलां देश प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वमेविष्टकार सदात्मका सदा त्वमेक्षरिणे नित्यदा मात्रात्मका सदा नारदमात्रास्ताय नित्यायानुचारविषेद सत्त्वमेव सन्ध्या सावित्रितं देवी जननी परा त्वयि दैतार देवी शुभ त्वयि दर्शिते जगति बलते देवी त्वं सर्वदा श्रेष्ठ श्रेष्ठ रूपां जगति महाविद्या महामाया महामेधा महास्मृति महाभूतमादेवी महासरी भगवतीं सर्वसर्वत्रे भागराजमानद्रिमोरजारुणादं श्री स्वामीश्वरी समृद्धमुद्रिबोधजना सौम्या सौम्यतरा सौम्य प्रतिसुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् वस्तु सर्वस्वाग्राम्यत सर्वस्या शक्तिः साधं कृते सदा याद्वा जगत्सर्वजगत्पतिदेव जगत्संसंद्रांसंहितायस्तं सा त्वमित्थं प्रभावैः स्वैरुदारदेवी संसुधां नो येतुरादर्शावसरमधुकैटपरमजगत्स्वामिनामृतदौलकबोधजगदामृतमेतमानसदुर्गार्पणमस्तु। ॐ श्री दुर्गार्पणमस्तु। सर्वे वै देवी ॐ सर्वे वै देवादेव मदन्तकाशितं महादेवी तथा ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च शून्यं च मानन्दानं त्वं विज्ञाने अहं ब्रह्मा ब्रह्मणि वेदव्यहं पञ्चभूतानि मखिलं जगत् वेदाहमवेदोऽहमवेदोऽविज्ञामविद्यामजामरजाहम् अथ चोर्ध्वं चिञ्चतिर्यच्छमहर्षिवेशविशरामविद्याधिधरविशदीवैः अहमिन्द्रवरुणाभूधर्म्यहमिन्द्राग्निवर्षणाभो अहं सोमतोष्टानभूषणं भगं ददामि अहं विष्णुवरुणं ब्रह्माणं ददामि अहं राशिसंज्ञासुरां नमो देवे महादेवे शिवाय शतं नमः। नमः प्रकृते भद्राय नियता प्रणता स्वधाम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुराणां देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मुद्देशमूर्जं द्वानाधीर्वागस्मानुसृष्टदेतु कालरात्रि धीमहि भद्रामृतबन्ध्वागामो योनिकमलावज्रपाणिर्गुहासा मन्द्रपुनर्गुहासकलामाय च पुरुषेशविष्मादादिबिन्दु ईशा आत्मशक्तिः ईशा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा ईशा श्रीमहाविद्या य एवं वेद स शोकं तरति। नमस्तेऽस्तु भगवते मातरस्मान् पाहि सर्वदा। सैषाष्टौ वसवः सैषैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा सोमपाश्च सैषा यातु धानासुरा रक्षांसि पिशाचा यक्षाः सिद्धा सैषा सुदर्शतमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा नक्षत्रज्योतिंषि कलाकाशादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणं देवीं भुक्तमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियधिकारसंयुक्तं वीतिहोत्रसमन्विताम् अर्धेन्दुरसनं दिव्याबीजं सर्वार्थसाधनम् एवमेकाचरं ब्रह्म यदेशुतचेतसा ध्यायन्ते परमानन्दमय ज्ञानं भूराशयः वाङ्माया ब्रह्मसूत्रस्मात् षष्ठमन्त्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुः संयुक्तः तृतीयकः नारायणसम्मिश्रो वायुश्चादयुक्तः विच्छिन्नवाणपूर्णस्यान् महदानन्ददायकः हृदपुण्डरीकमध्यस्थां रामदासोरिसमप्रभां पाशाङ्कुशधरां सौम्यां वज्रदाभयहस्तकां त्रिनेत्रां रक्तवस्त्रां भक्तकामदगां भजे। नमामि तां महादेवीं महाभयविनाशिनीं महादर्गभक्षिणीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादोर्जानन्ते तस्मात् उच्यते अव्यया यस्यान्तो न लभ्यते तस्मात् उच्यते अनन्ता यस्या लक्ष्यं न उपलक्ष्यते तस्मात् उच्यते लक्ष्या यस्या जडमनोपलभ्यते तस्मात् उच्यते अजा एकैव सर्वत्र वर्तते तस्मात् उच्यते एका एकैव विश्वरूपिणी तस्मात् उच्यते नैका अत एव उच्यते अव्यया अनन्ता लक्ष्या चैका नैकेति मन्त्रणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां जन्मयाधीता शून्यां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकृता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणम्। इदमधर्मशेषं योधीते स पञ्चधर्मशेष जपफलमाप्नोति इदमधर्मशेषमज्ञाता योषं शतलक्षं शब्दाप्ति सूर्यासिद्धं न विन्दति शतमष्टोत्तरं च सुभरश्चर्याविस्मृतः दशवारं पठेद्यस्तु सदैवाभिपञ्चते महादुर्गानदरति महादेव्या प्रसादतः सायमधीयानो दिवसगतं पापं नाशयति प्रातरधीयानो रात्रगतं पापं नाशयति सायं प्रातर्ज्ञानो पापं भवति क्षीरे तुल्यसन्ध्यायां जप्ता वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्ता देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्ता प्राणानां प्रतिष्ठा भवति भौमाश्वर्या महादेवी सन्निधौ जप्ता महामृत्युं तरति स महामृत्युं तरति य एवं वेद। श्रीदुर्गार्पणमस्तु। श्रीगणपतिर्जयति। ओम अस्य श्रीनवाणमन्त्रस्य ब्रह्मविष्णुरुद्रार्ष गायत्री छन्दांसि श्री महाकाली महालक्ष्मी महासर्वदेवता ऐं बीजं ह्रीं शक्ति क्लीं कीलकं श्री महाकाली महालक्ष्मी महासर्वदेवते जपे विनियोगः ब्रह्मविष्णुरुद्रार्ष शिरसि गायत्री छन्दभ्यो नमः महाकाली महालक्ष्मी सरस्वती देवताभ्यो नमः ऐं बीजाय नमः गोये हस्तप्रक्षालनं ह्रीं शक्ति नमः पादयोः क्लीं कीलकाय नमः नाभौ ऐं ह्रीं क्लीं चामुण्डा वज्रे ॐ ऐं अङ्गुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डानामिकाभ्यां नमः ॐ वीर्यकृष्णाभ्यां नमः ॐ ऐं ह्रीं चामुण्डा वज्रकृतगुष्ठाभ्यां नमः ॐ ऐं हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा ॐ क्लीं शिखाय वषट् ॐ चामुण्डाय कवचाय हों ॐ वीर्यकृष्णाय वषट् ॐ ऐं ह्रीं क्लीं चामुण्डाय वज्रस्त्राय वषट्। ॐ ऐं नमः शिवाय। ॐ ह्रीं नमः दक्षिणनेत्रे। ॐ क्लीं नमः वामनेत्रे। ॐ चां नमः दक्षिणकर्णे। ॐ हुं नमः वामकर्णे। ॐ डां नमः दक्षिणासपुटे। ॐ ऐं नमः नासपुटे। ॐ ह्रीं नमः मुखे। ॐ चिं नमः गुह्ये। हस्तप्रक्षालनम्। ॐ ऐं दिग्न्यासः। ॐ ऐं प्राच्यै नमः। ॐ ऐं अग्निः नमः। अनन्तजडाय नमः। ब्रह्मणेते नमः। क्लीं प्रतीच्यै नमः। क्लीं वाय पञ्चामुण्डविजय नमः। चामुण्डेश्वरी नमः। चामुण्डविजयोर्ध्वाय नमः। ॐ ऐं चामुण्डविजय भूम्यै नमः। खड्गं चाग्रगदेषु चापपरिघा शूलभुषुण्डें शिरः शङ्खां सन्दधतीं करे श्रीनयनां सर्वाङ्गभूषावृतां नीलाश्मदुतिमास्यपाददशकां सेवे महाकालिकां यास्तौ स्वपिते हरो कमलजो हन्तुं मधुं कैटभम् अक्षस्रपरशुं गदेषु कुलिशं परमं धनुष्कुण्डिकां दण्डां शक्तिमसिं च जन्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधते हस्ते प्रसन्नाननां सेवे शैरिवमर्दिनीमिह महा लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्ताब्जैर्दधतीं गणान्तविरस शीतां सुदुर्गप्रभां गौरी देहसमुद्भवां त्रिजगता माधारभूतां पूर्वामातृसरस्वतीमनुभजे शुम्भादिदैत्यारिणीम्। ॐ ऐं ह्रीं लक्ष्मालिकायै नमः। ॐ महाबाले महामाये सर्वशक्तिस्वरूपिणे चतुर्वर्गस्त्वयिनस्तन्मान्विसव। ॐ अविघ्नं कुरु माले प्रणमामि दक्षिणकले जपकालसिद्ध्यर्थं प्रसीद मम सिद्धये। मालाधिपते सुसिद्धिं देहि देहि सर्वमण्डलं साधिनी साधय साधय सर्वसिद्धिं परिकल्पय परिकल्पय मे स्वाहा। हन्तुं मधुं कैटभम्। ॐ शण्डिकाय मायिमा वाचा मणिसूर्यतने यो मनुपतिदेशम ईशामय तदुत्पत्तिमिस्त्रात् गदतोपमा महामायनुभावेन यदा परमन्त्रादिवास भूमा वणितन्योरवेः स्वरोचिषेन्द्रे स्वरोचिषेन्द्रे श्रुतो नाम राजा समुद्रमण्डले तस्य बाले सम्यक् प्रजापुत्रादिवसान् बहुशद्रम भूभागोला विध्वंसनाथसिद्धैर्वद्युतमधिपुरुदण्डिना न्यूनैरपि गोला आक्रांत समाभक्त सदा प्रबलारिभि अमाधर्बलिभिर्दर्शन् जुर्बलसबलं कोशबलं जाबलं चित्राभि सुपरितः तदं मृगया व्याचन्त स्वां सुभूते कागहे महर्षिकामगानवरं शतता समुद्रासीत् द्विजवरस्वेदसप्रतश्रदाकीर्णं मुनिजो कालं च पूर्णादिं सर्गदायतस्य विचरतस्मिन् मुनिवराश्रमे सोचितक्षेत्रं मत्फलपालितं भूमया हीनं दूरमिदं मद्भृत्यैर्दर्शितै धर्मते भारतेन वा न जाने सर्वदानमेश्वरमद मम वैरिवशं यातकानुभोगं लप्स्यते ये मानुगता नित्यं शातधनभोजनैः अनुवृत्तिं ध्रुवं तेजं कुर्वन्त्यनुमेकृतम् अस्मैशीलैस्तैः ते गुर्वद्भिः सतं व्ययं सुनितस्वदुःखेन च भूषुभूषति एतज्जाने सतं चिन्तयामास पार्थिव तत्र प्राशमाभ्यासे पुरुषमेकं तेषु किं भवत स्नेहभग्नाभिमानसम् एवमेतदा परावारसुतं वच किं करोति वन्दादिमनुष्यामः ये सन्तजपति स्नेहं धर्मं परिणाशिता पतिजनहार्दं च अधिदशे मे मनः किमिदन्नापि जानामि जानामि महामते यद्वै भ्रमणं विजयतं गुणेषु तेषां तदेव निःश्वासो धर्मं जायते किं करोमि किं न मनर्देशो विधिस्वेषं मार्कण्डेवाच तथा सरस्वती समस्तं समाधिनां विश्वसृष्टिप्राप्तिः सतमं तत् यथा न्यायधारतेन समेतम् उपविष्टो कदा चक्रधर्मेशपार्थिवं राजोवाच भगवत्सामहं प्रष्टुमिच्छामि एकमतसुतत् दुःखायं मे मनसा सुचिताय तदाम्बिना मम तमृतराज्यस्य राज्यं केषु क्लेशभिः जानतो वेद आज्ञस्य किमिदं निसद्म अयं च निगतः पुत्रे दारुभिदोषितः स्वजनेन च सङ्गतदेशो प्राप्यते एवं यदा अहं च दुःखितौ कृष्णदोषे विषये मम कुशमानसौ तत्किमिदं महाभागाय मोहज्ञानमपि मम च भक्तेषा विकल्पस्मृता ऋषिर्वाच ज्ञानमस्ति समस्तस्य चतुर्विषयगोचरे विषयश्च महाभागयाति चेवर्तकुले दिवान्यप्राणं न केचित् रद्धं दत्ताफले केचिदिवर्ता रात्रप्राणतुल्यदृश्य ज्ञानमेव असत्यं किं तु तेन हि केवलं यतो ज्ञानपसर्वे पशुपक्षिमखाद्य ज्ञानं तथा मनुष्याणां यतेषां पक्षिणां मनुष्याणां च यतेषां तुल्यमनस्तवयोः ज्ञानमेव संसार राजोवाच भगवान् काय देवी मामाधिया भवान् प्रवीतकृतमुत्पन्ना सा कर्मसा यत्प्रवाच सा देवी यत्सर्वा स्वरूपतद्वा तथां सतमिच्छामि यतो ब्रह्मदामर ऋषिर्वाच निर्देशकमूर्तितः सर्वसमदं दावितत्वं श्रुतं भवान् देवानुगसिद्धमाविरति सहिता उत्पन्नता लोके सर्वविद्यते योगिनां याचि विश्वजगते कारणविगते अस्ति ईशेषकल्पाने भगवान् भो तदा द्वावसरो घोरविज्ञातमधुकैशोकटमलद्भुतन्तुब्रह्माणमन्तसनामिकमनिष्णो त्वयेतो ब्रह्मावसरं। विष्णु ब्रह्मणो शक्तिं दत्तौ तस्य उदासनः गजभाजे सहस्रगणैः यदि क्रोधसमात्मादात्मापदन्तमासुरं सा चित्ता मया द्वयतित्रैव सुदेवताः ऋषिर्वाच एव मुक्ता समुत्पद्य सर्वतमाश्रमादिनक्रमकण्ठेजशैर्दार्य तदासोऽपि उदाग्रान्तया निजमुखाददा प्रतिष्कन्ते वासुदेव समृद्धः तदनिष्कान्ते वासुमानवासरादया वासनादेव तृतीयो सहस्र दुर्गा प्रणमस्तु ध्यानम्। ॐ कालां प्राभां कटाक्षैररिकुलभयदां मौलिवने दुरेखां शङ्खां चक्रां कृपाणं त्रिशिखमपि करैरुद्वहन्ति सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ति ध्याये दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सेवकामये। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहते वीरे तस्मिन् दुरात्मनि सुराधिबले च देव्या तुष्टुवो प्रणतिनं प्रशिरोधरांसा वाग्भिर्रसकुलगोगमचारुदेहा देव्यायया ततमिदं जगदात्मशक्त्या यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मारशनैव तुमलं बलं च सा चण्डिका जगजगरिपालयनाय नाशाय चाशुभभयसमधिकरोतु या श्री स्वयं सुकृतिना भवने स्वलक्ष्मी पापात्मना हृदयां हृदये सुबुद्धि श्रद्धा सदा कुलजना प्रभवस्य लज्जा आन्त्वानदास्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्तमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवे सुचरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतु समानजगदात्रिभुवनमखिलं। त्वमाद्यायस्या समस्तसुरता समुदीरणेन त्रितिं प्रयाति सकलेषु मखेषु देवी। स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रोचार्यसे त्वमत एव जने स्वधा च। या समस्तदोषै विद्यासि सा भगवती परमाहि देवी। शब्दात्मिका सुविमलर्यजुषां मुद्गीतरम्यपदपाठवतां च साम्ना देवी त्रयी भगवती भवभावनाय माता च सर्वजगतां परमार्तिहन्त्री। मेधासिरे विविदिताखिल शास्त्रसारं दुर्गासि दुर्गभवसागरनोरसङ्गं श्रीकैटवारिहृदयैककृतादिवासं गौरी त्वमेव शशिमौलिककृतप्रतिष्ठा। ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तं अत्यद्भुतं प्रहृतमारुषा तथापि वक्तां विलोक्य सहसा महिषासुरेण। दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराल मोद्यच्च चित्रं निर्जीव्यते कुपितान्तकदर्शनेन। देवी प्रसीद परमा भवति भवाय सत्यो विनाशयसि भो भवति कुलानि। ज्ञातमेतदधुनैव यदस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य। ते सम्पदा जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्ग। धान्यास एव निवृतात्मजभृत्यधारा येषां सदा हृदयदा भवति प्रसन्ना। द्रव्याणि देवि सकलानि सदैव कर्म न्यायाकृतः प्रतिदिनं सुकृति करोति। स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननुदेवि निना। दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्ति स्मृता पतिमतीव शुभां ददासि। दारिद्र्यलोकभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदा रचिता। हेभिर्हते जगदुपैति सुखं तथेति कुर्वन्तु नाम नरकाय चिराय पापं सङ्गं मृत्युमधिगम्य दिवं प्रयान्तो मात्वेति नो न महितां विनिहंसि देवी। दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरादर्शु यत्प्रणोषि सहस्रं लोकान् प्रयातुर्भवोऽपि सहस्रभूता। एतं मदिर्भवति तेष्वपि ते खड्गप्रभानिकरविस्फुरणैस्तथोग्रे शूलाग्रहान्ति निवहेन दिशो सुराणां। यन्नागता विलयमंशुमदेन्दुखण्डा योग्यानं तव विलोकयतां तदेतद्। दुर्वेदवेदशमनं तव देवि शीलं रूपं तदैतविजयन्तमधुर्विपन्ने वीर्यं चान्तयदेव पराक्रमाण वैरीष्वपि प्रकटितेव दया त्वयेतं तेनोपदेशमहता। बलुतेज पराक्रमस्य रूपं च शत्रुभयकारतिहारि गोत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रये त्रैलोक्यमेतदखिलं त्रिपुरासनेन त्रातं त्वया समरमूर्धनि देवि यत्त्वं नीतामिवं रिपुगणाभयमाप्यपास्कमस्माकमन्दसुरारिभवं नमस्ते। शूलेन पायिनो देहि पाहि खड्गेन चाम्बिके घण्टासुरेण न पाहि चापजासुरेण च। भद्रकाली भगवान ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जे दधतीं घनान्तविलस शीतांशुतुल्यप्रभां गौरीं देहसमुद्भवां जगता पूर्वामाद्रसरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीं। ॐ क्लीं विसर्वाचः पुराशुम्भाभ्यां असुराभ्यां श्रीपतेः त्रैलोक्यं यज्ञभागश्च हितमुदुलाश्रयात् तावेव श्रोतां तद्वधिकारं तथैतदुम् कौबेरमयजास्यं च शङ्करादेवनश्च तावे प्रणतिं च चक्रवर्मिं कर्म च ततो देवाभिमूता पश्चाच्च पराजिता यथाधिकारास्ताभ्यां सर्वे कृता मासुराभ्यां तां देवीं संसारात् पराजितां तयास्माकं भगवतो यथात्सु स्मृताखिलां भवतां नादस्यामि दीक्षास्वात् तत्क्षणात् परमापदः इति कृतामधिं देवाभिमन्दमहेश्वरं जग्मुस्तत्रदेवेषु देवावचो नमो देवे महादेवे शिजाविष्णु नमः प्रकृते भद्राय प्रणतः रुद्राय नमो नित्याय गौरी धात्रे नमो नमः ज्योत्स्नाय चेन्दुरूपिणे नमः कल्याणे सिद्धि कुर्मो नमः नैर्देव नमः लक्ष्मी शर्माणि नमः नमः दुर्गाय दुर्गाय सर्वकारिणे ख्यातिदेवी कृष्णाय सम्राय नमः आदि सौम्यादिरुद्रानाथस्य नमो नमः नमो जगदीशाय देवी नमो नमः या देवी सर्वभूतेषु विष्णुमातृशब्दा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जागरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्यारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वदोषाधारप्रशस्ता नमस्तस्यै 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 नमो नमः। या देवी सर्वकान्तिरप्रशस्ता नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु वृद्धिरूपेण नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु स्मृतिरूपेण नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु दयारूपेण नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु मातृरूपेण नमस्तस्यै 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 नमो नमः। या देवी सर्वदेषु भ्रातृरूपेण संस्था नमस्तस्यै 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 नमो नमः। इन्द्रियाणां भूतानां भूतेषु नमो नमः। चेतिरूपेण जगदत्त नमस्तस्यै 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 नमो नमः। सदासुरैव सदासुरैर्नदिनेषु नरोदसानरुवेरीश्वरै एवं स्तवादेवतानां देवानां पार्वती स्नान्वयो जाह्नव्यानिवन्दनां सावृतां सरासपूर्वके स्वेदेदृगासरिगोपादश्चभ्यसमुदाद्वाविश्वासूत्रं समृत्यानुकाकृते देवसमेते समरेण शुम्भे प्रायते श्रीशुकुराभ्यस्य पार्वती सुताम्बिकां कौशिकेति समस्तलोकीयते दर्श्यामि ताभ्यां कृष्णात् भूषाकारवते कालिके समाख्याते मातृपदाश्रयां ततोऽम्बिका परं रूपं विक्राणं सुमनोरं तदसुदण्डो मृदुष्टमूर्त्या प्रत्युषमन्यसंमयो ताभ्यां मायाशाख्यादेवमनोरां याभ्यास श्रीमाय वासयन्ति हिमाचलं नैवतान्तकचिद्रूपं दृष्टं वेदनिरुद्धं व्यासकां देवीकृतां सुरश्रीश्रवं श्रीरत्नमणिशावाङ्गी ज्योतिर्वन्दे देवसुतां जातदृष्टां देवेन्द्रतां भगवान् विष्णुं यानि मणयोग्याङ्गजावासुदेवे प्रभुं त्रिलोके समस्तानि समृतां पान्तविग्रहे ऐरावतसमानितवजनं बन्धरातं पारिजातश्चायां जगद्वैचैश्रयां विमानमसयुक्तो वेददृष्टिरेन्द्रसन्तेन्द्रेरत्नपूर्णान्यं तत् यदासीदिदोद्भुतं निद्रेशमापदमानितो धनेश्वराः चापमालां पङ्कजां छत्रं देवानं गेहे काञ्चस्वावितिष्ठति चन्द्रमरोजपरायते मृत्युरुकान्तानां शक्तिरेव त्वया हता वाससराशे भ्रातृस्त्वपरिग्रहे विसुमासजातश्च समतात्मवाजगे वज्रनिरतौ तुभ्यां विशोचे च पापसे एवं रत्नानि समस्ताङ्गार्थानि ते श्रीरत्नमीशा कल्याणि त्वया कुसुमाङ्गे वृषवाच निशमेति वच संवत्सरामुण्डयो प्रियमासदूतं दूतं दिव्यमासम् यदि चेत् वक्तव्या सागत्वा प्रसन्नामहं या चापि संप्रीतिदाकाय त्वया लघु तदा देवी अभ्याताके सर्वासु देवी योगिनो निजताज्ञा कृतिकारी सहिता समुद्रं मम त्रिलोक्यमखिलं मम देवा वसामुगा यज्ञवाहनं सर्वान् पासामि पृथक् पृथक् त्रिलोक्ये रत्नानि मम पश्यामि सदा तदेव रत्नं दत्त्वा देवेन्द्रवाहनं क्षीरोदाभिसंवृतं मधुरं वामरे उच्चैः दत्त्वाधिपत्ये यानि च मां देवेषु पूर्वेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां तं देवी लोके मन्विमों साधुमस्तापगच्छति मां भवस्मर्जं पापेन सम्भवद्वैकुरुक्रमं सम्भवतुं स्नायुं तत्र पुनः सीयत परमेश्वरं प्रापसरे मत्प्रग्रहाद एतद्बुद्ध्या समालोचनं प्रवर्तिग्रहं प्रजानुवाचः एतिका सा देवी गम्भीरां दर्शदा जगो दुर्गा भगवती भद्रा एदं धारते जगद्दिव्यवाच सत्यमुदं तया नाथमिथ्या किञ्चित् त्रिलोक्याधिपति सम्पूर्णशम्भे यं दोषज्ञातं मिथ्या दीयते कथं श्रीयत्कालबुद्धि प्रतिज्ञाय कृतापरा एवं जयते सङ्ग्रामे यो मे द्रव्योरते यो मे पृथिव्यो लोके समे व्रता भविष्यति तथा गतसम्बन्धो दूतोवाच अवलिग्नासमेवं त्वं देवी ब्रूहि त्रिलोके पुष्पांस्ते सम्बन्धसम्भयो अन्येषां यद्या देवानुगैर्दैष्टं देवी किं पुनः स्त्री त्वमेका इंद्राद्या सकला देवा स्तोषेषां न संशयो सम्पादीनावतमस्त्रां श्रीदयासि सम्मुखः सा त्वं पाठं सुन्दरसम्भयो केशाकर्मनिर्बुधगौरवामागमिषति देव्योवाच एवमेतद्वने शम्भो निशम्भशादेवां किं गुरुमेतनान्दं निष्ठापुरां। स त्वं गच्छामि युक्तं ते यदेतत् सर्वमादृतः तथा चक्षुषाय स च युक्तं करोतु। ॐ श्री मार्कण्डेय यजश्रीमद्मार्कण्डेय सवर्णमन्त्रे देवी मातृदेव्यादूतसंवादो नाम पंचमोऽध्याय श्री भगवती प्रणमस्तु। ध्यानम् ॐ नागाधीश्वरमीश्वरां फणिफणो तं सूरो रत्नावलीं भास्वते यतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्गनिलयां पद्मावतीं चिन्तये। ॐ ऋषिर्वाच यद्याकर्णवचो देव्या सदोर्सुवर्पूर्तः समाचर समागम्य राजाय सुराज तस्दोदस्तव्याज्ञामाकण्ठ्यासुरार्थ सक्रोधासवं प्राहादित्यावादगन्धूम्रलोचनां हे धूम्रलोचनासु त्वं स्वस्नेन शिप्रभारतः समानाय बलादृष्टं केशार्कणमिवरां तत्परित्राणरेदशिद्रभेदिष्टत्वापः सहन्तव्यमरो वापि यक्षुगन्धर्वेव। ऋषिर्वाच तेनागितस्य शीघ्रं च दैत्यो धूम्रलोचना वृतषष्ट्या सहस्रं दूतं स दृष्ट्वा तां नासंस्तं जगादोषे प्रादीनं मूलं समुन्नसंभयो न चेत् प्रत्याद्भवनि मध्वार्थवेशति ततो बलाय सेव केशाकर्षणविफलां। देवी उवाच दैत्येश्वरे वैतो बलवान् बलसम्प्रदा बलानय मामेवं तदा किं ते करोम्यहम्। ऋषिर्वाच इति तन्नो सम्यक् धावतो श्रीमूलोचनाम् ओङ्कारेणैव मानवसमासागसकाराम्बिकां पदकृतं आसीन्यमस्मरणां तदाम्बिकां वर्षाय यदीक्षणे सदासागते परत्वयि ततो तदा गोपादत्वा नादं सुवीर्वं पादासुरसेनायां सिंहो देवास्वाहनं कांचित्करप्राणेन दैत्यानास्तेन चापरान् आक्रम्यचादरेणान्यासजगानमासरान् केषाञ्चित् पाठयामास नखे कोष्ठान् केसरी तदातलग्रहणे श्रीकृतवान् पथक् विच्छिन्नबाहो शिरस कृत्वा स्निर्धापरे अपोजरुद्रं कोष्ठादन्ते केसरः तदेव सर्वं क्षीयमितं आत्मनां केन केसरनां देव्या वारेणात्मकोपिना सप्तात्मसमं देव्या नितं धूम्रलोचना बलं चदैतं वृत्सं देवी केसरनां तां चुकोपयत्याद्वेदसंवर्षं आज्ञापयामास चण्डमुण्डमाश्रये हे चण्ड हे मुण्डवरे गौरी कृपार्धै तत्र गच्छत् गत्वा सा समानीयतां लघुं केशवादिकृत्य वध्वा वा यदि सुवंशयोधै दासेसा युद्धे सर्वेश्वरी प्रेरणातां तस्यामतायां दष्टायां सिंहे च विपादे शीघ्रमागम्यां वध्वां गृहीत्वा तामथाम्बिकाम्। ॐ जय श्रीमद्वार्कण्डेय श्रावणे मन्त्रे देवी महात्मये सुम्भ निशुम्भ सेनानी धूम्रलोचन नाम सरस्वत्याय अर्पणमस्तु। ध्यानम् ध्यायेयं रत्नपीठे सुकलकलपटितं शरणवतीं श्यामलाङ्गीं रण्यस्नेकाङ्घ्रिं सरोजे शशिकलधरां वल्लकीं वादयन्ति कल्हाराबद्धमालां नियमितविलसच्चोलिकां रत्नवस्त्रां मातङ्गीं सङ्गपात्रां मधुरकोद्भासिबालाम्। ॐ ऋषिर्वाच आगितास्ते ततो दैत्याश्चण्डमुण्डपुरोगमा चतुरङ्गबलोपेता ययुरभ्युदितायुधा तदरसस्ते ततो देवी सदासां व्यवसतां सिंहयोस्परे शैलेन्द्रसिंहे महति काञ्चने हे दृष्ट्वा तां समासाद्योत्मतां च क्रोधता आकृष्टा परासिदारास्ततान्ये तत्वीपरां तदा कोपं चकारोचैरम्बिका तां विप्रदे कोपेन च वचनं वसीजनावबुधा भ्रकुटीकुटलातास्यादराटफललातां काली करालवदनां निष्कान्ता शिवासनी विचित्रखड्वाङ्गधरा नर्माला विभूषणां दीपे चरुम्बराधीना सुपांसाद्वैरवा अधिविस्तरवदा जिह्वालना भीषणां निमग्नारगमनाय नानापूरदन्तमुखा सापि नाभूताय खादयन्ति मासरं सैन्ये तत्र सुरारीणां वक्षे तद्बलम् पाषणिका कुशज्ञागी गणघण्टासन्नतां समाधुया व्यस्तेन मुखे शिववर्णां तदेव सुविधं सुरगैरथं साधना सह। निशितवस्त्रे दशनश्चायवन्ति वैभवम् एकं चक्राय केशसु ग्रीवायां चापरां पादेनाक्रमसेवानामुत्सान्वितमुदयत् तेन मुक्तानि सहस्राणि महास्राणि सहस्रे मुखेन चक्राय रोषात्रे तामपि बलनां तद्बलं सर्वमसुराणां पुरात्मनां मम रक्षासाय नाराय चारदाय यतदा असनायता केसरी केसरी खट्वांग दानता जगमोस्तार नामसुरादाना प्रियस्ता सचिन तदा बलं सर्वं सूत्राणं निवादितं दृष्ट्वा चण्डोर्बुद्धावतां कालीमद्वीषणां सर्वर्षिण महाभीममाक्षितं महासुर साधयामास क्लेश चण्डमुण्डशुद्धै सहस्रश तानि चक्राणि कानि विषकामान् तन्मुखं परिणमुदां विमानानि समूहनि गणूर्धं ततो जहाज भीमं भैरवदानरी काली कराल सहस्रतुर्दशरोद्रा उत्थाय च माहि देवी चण्डमुण्डदा प्रेत्वा चासकेशु अतमुण्डोऽभ्यधावतां दृष्ट्वा चण्डं निपात तमप्यता भूतोऽहं सा खड्गां विदारितं सुषा अत हि चण्डं निपातं मुण्डं च सुमहा दिशोदेशे भया शिरशृण्डशिकारे च गृहीत्वा मुण्डमेव च प्राचण्डः समीपवृत्ति चण्डिकां मया तवात्र हतो चण्डमुण्डो महाबलो युद्धयज्ञे स्वयं शम्भो निशुम्भं च निशसि विसुर्वाच तावानीतो दृष्ट्वा चण्डमुण्डो महासुरै उवाच काली कल्याणी ललितं चण्डिकावच यस्मा चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्यात्या देवी भविष्यति। ओम जय श्री मार्कण्डेय प्राणी श्रावण मंत्र देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्याय श्री देव्यार्पणमस्तु। ओम अरुणां करुणां तरंगिताक्षी दशपाशाङ्कुशबाणचापहस्तां अणिमां देवीरां मयूखै रहमे देव विभावये भवानी। ओम विष्णुवाच चण्डे च नित्ये विनिपाते बहुलेषु च सैन्येषु क्षेषेषु सुरेन्द्रा तथा कोपराधीनशेदा सम्प्रदावान् उद्योगं सर्वसैन्यानां दैत्यानां अद्य सर्वदैत्या अम्बूनां सुरबलैवता कोटिवीर्याणि पञ्चादशसहस्राणां कुलान् वै शतं कुलान् धूम्राणां वैगच्छ समायुज्या कालकादोर्धामोर्या कालकेशा दास्त्वा यदाय सत्यानर्यास्तु आज्ञाय सुमदामः इत्याज्ञा सुपतिः शम्भो भैरवशासनं निर्दगां महासैन्यं सर्वैः आयतजन्निकादृष्ट्वास्तनेयतिमभीषणां जाज्वने बोधयामास धरणीगुरुनान्दं तथा सिंहो महानदापति कृतवान्दव घण्टासननादाम्बिकासु वेद घण्टानां नादपूरिसाङ्गां निनादेशि काले जिग्मे तं निनाद उग्रस्य दिनशने चतुर्धं देवी सिंहस्था काली शरीरेषु प्रभारता एतस्मिन् अन्तरे रूपविनाशाय सुहृदां भवाय सिंहानां गिरीशपर्वाणता बृहेशौर्याभिषुनां दशुषया शेषभ्यो बृहस्पते तदुपनिषन्निकायो विदुपं तद्वेतच हंसयुक्तविमानाग्रे साक्षुदकमण्डलो आयात ब्रह्माण्ड शक्ति ब्रह्माणि सा विधीयते माहेश्वरी प्रसावुडात् सूर्यदुर्धारणी महाबलया चन्द्रभूषणा कौमारी सिद्धस्ता च मयूरो वाहना योद्भूमयार्घ्यो रूपिणी देव श्री विष्णवी शक्ति गरुडपट संस्था शंख चक्रदा शांति घटना विमाय यज्ञवारा मतलं रूपव्या वृतहरि श्री सखाई तत्र पाराय विन्दनु नारसिंह सिंहस्य वृत्ति सदृशं प्रभो प्राप्ता सत्र षडाक्षर संगतिः प्राप्ता सहस्रया यथा परिवृतास्ति भीषणासो देवशक्तिभिः अन्यन्तासु शीघ्रं मम विद्या चण्डिकां देवी शरीरदात्र विनिश्रान्ता भूषणा चण्डिका सदृशा निशुम्भं च दानवति गर्वितो ये चानि दानवा चतुर्धा समस्तः त्रैलोक्यमिन्द्रो लभतां देवा सन्तविभजा त्रिगच्छद। पिशेतेन वा एवं तेन तया देव्या शिवस्वयं शिवदूते ब्रह्माणि चक्रेण वैष्णवे भक्ति राजा ध्यानम ओम बलरविद्युते बिंदु किरीटा तुंगकुचनदांकुशपाशा भीतिकरा प्रभजे भुवनेशम्। ओम शिर्वच देव्याहते तत्र महासुरेन्द्रे सेन्द्रासुरवने पुरोरमास्तां कात्यायनीं तुष्टुपुरिष्ठलाभा विकाशे वक्तव्यविकशितोषं देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरि देवी चराचरस्य आधारभूता जगतस्त्वमेका माहेश्वरूपेण यतस्थितासि अपं स्वरूपस्थितया त्वयित दाप्यायते कृष्णमलङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया समोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्ता तव देवी भेदा स्त्रिया समस्ता सकला जगत्सु त्वयैकया पूरितममयैतत् काते स्तुतिस्तव्यपरापरोक्ति सर्वदा देवी सर्वमुक्तिप्रदायिनी तव सदा भवन्तु परमोक्त्य सर्वस्य बुद्धिरूपेण जनसृतिसस्ते स्वर्गापदे देवी नारायण नमस्ते कलाकाशादिरूपेण प्रणामप्रदायिनी विश्वस्वप्रदोषके नारायण नमस्ते सर्वमङ्गल माङ्गल्ये शिवे सर्वदशाधिक शरणब्रह्मके गौरी नारायण नमस्ते सृष्टिविनाशनं शक्तिपतिस्नात्रे गुणाश्रयपरमे नारायण नमस्ते शरणागत दीनाथ परित्राणपरायणे सर्वस्य देवी नारायण नमस्ते हंसयोगी मानसे ब्रह्माणि रूपधारिणे कौशाम्बचर्ये देवी नारायण नमस्ते शूलचन्द्रायुधरे वृषभवाहिनी माहेश्वरी स्वरूपिणी नारायण नमस्ते महेश्वर मुकुटप्रदे महेश वरारोपणेशवे नारायण नमस्ते सिंह रूपे नौकरनाथविद्या विरोधमे त्रिलोकत्राणसे नारायण नमस्ते गिरिनी महावज सत्रणे नोचले विद्वान हरिचले नारायण नमस्ते शिवदूती स्वरूप नाथदति महावरे गुरुवे महारवे नारायण नमस्ते सकलाल भद्रे श्रीरमाल भजने चामुंडे मडवत्रे नारायण नमस्ते लक्ष्मण जी महावेदे सरस्वती सरस्वती ध्रुवे महारात्रि महावेदे नारायण नमस्ते वेदे सरस्वती वेदे भूति भावतामसि नियते तपसि देशे नारायण नमस्ते सर्वस्वरूपे सर्वेश सर्वशक्ति समन्विते कस्लायिनो देवी दुर्गे देवी नमस्ते देवतनं रोगन शेषन बहन से दुष्टा रुष्टा तो कामन सगलान भेष्टान त्वामाशितानां त्वामाशिताया शतां प्रयान्ति एतत्कृतं या कदनं त्वयाद्य धर्माद्वेषां देवी महासुराणां रूपैरनेकै बहुधात्ममूर्तिं कृत्वाम्बिकेतत् प्रकरोति कान्यां वेद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च कल्पदन्या ममत्वगर्तीति महान्धकारे विभ्रामयते तदतीव विश्वं रक्षांसि यत्रो हविषाश्च नागा यत्रारयोधस्यो बलानि यत्र धावनलो यत्र तथा मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका।